भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद् भागवत। पांचवा स्कंद चल रहा है और अध्याय 11। ब्राह्मण उवाच अकोविदः कोविदवादवादान् वदस्यथो नातिविदां वरिष्ठः न सूरयो हि व्यवहारमेनं तत्त्वावमर्शेन सह मनन्ति। तथैव राजन्नुरुगार्हमेधवितान्वेद्योरुवृजम्भितेषु न वेदवादेषु हि तत्त्ववादः प्रायेण शुद्धोऽनुचकास्ति साधुः न तस्य तत्त्वग्रहणाय साक्षात् वरीयसीरपि वाचः समासन् स्वप्ने निरुक्त्याग्रहमेधि सौख्यं न यस्य हेयानुमितं स्वयं स्यात्। यावन्मनोरजसा पुरुषस्य सत्त्वेन वा तमसा वानुरुद्धं चेतोभिराकुतिभिरातनोति निरङ्कुशं कुशलं चेतरं वा स वासनात्मा विषयोपरक्तो गुणप्रवाहो विकृतः षोडशात्मा बिभ्रत्प्रथङ्नामभिरूपभेदम् अन्तर्बहिष्त्वं च पुरैस्तनोति दुःखं सुखं व्यतिरिक्तं च तीव्रं कालोपपन्नं फलमाव्यनक्ति आलिङ्ग्यमाया रचितान्तरात्मा स्वदेहिनं संसृतिचक्रकूटः तावानयं व्यवहारः सदा विक्षेत्रज्ञसाक्ष्यो भवति स्थूलसूक्ष्मः तस्मान्मनोलिङ्गमदो वदन्ति गुणागुणत्वस्य परावरस्व गुणानुरक्तं व्यसनाय जन्तोः क्षेमाय नैर्गुण्यमथो मनः स्यात् यथा प्रदीपो घृतवर्तिमश्नन् शिखाः सधूमा भजन्ति ह्यन्यदा स्वयं पदं तथा गुणकर्मानुबद्धं वृत्तिर्मनः शयतेऽन्यत्र तत्त्वम्। एकादशासन्मनसो हि वृत्त्य आकुतयः पञ्चधियोऽभिमानः मात्राणि कर्माणि पुरं च तासां वदन्ति हैकादशवीरभूमिः गन्धाकृतिस्पर्शरसस्रवांसि विसर्गरत्यर्थभिजल्पशिल्पाः एकादशं स्वीकरणं ममेति संयामहं द्वादशमेक आहुः द्रव्यस्वभावाशयकर्मकालैरेकादशामी मनसो विकाराः सहस्रशः शतशः कोटिशश्च क्षेत्रज्ञतो न मिथो न स्वतः स्युः। क्षेत्रज्ञ एता मनसो विभूतिर्जीवस्य माया रचितस्य नित्याः आविर्हिताः क्वापि तिरोहिताश्च शुद्धो विचष्टे ह्यविशुद्धकर्तुः। क्षेत्रज्ञ आत्मा पुरुषः पुराणा साक्षात् स्वयं ज्योतिरजः परेशः नारायणो भगवान् वासुदेवः स्वमाययात्मन्यवधीयमानः यथानिलः स्थावरजङ्गमानम् आत्मस्वरूपेण निविष्ट ईशेत एवं परो भगवान् वासुदेवः
क्षेत्रज्ञ आत्मेदमनुप्रविष्टः न यावदेतां तनुभृन्नरेन्द्रं न यावदेतां तनुभृन्नेन्द्र विधूय मायां व्युनोदयेन विमुक्तसङ्गो जितषट्सपत्नो वेदात्मतत्त्वं भ्रमतीह तावत् न यावदेतन्मन आत्मलिङ्गं संसारतापावपनं जनस्य यच्छोकमोहामयरागलोभ वैरानुबन्धं ममतां विधत्ते भ्रातृव्यमेनं तदभ्रवीर्यम् उपेक्षयाध्येधितं प्रमत्तः गुरोर्हरेश्चरणोपासनास्त्रो जहीव्यलेकं स्वयमात्ममोक्षम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचम स्कंधे ब्राह्मण रहुगण संवादे एकादशो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ द्वादशो अध्यायः। रहुगण उवाच नमो नमः कारणविग्रहाय स्वरूपतुच्छीकृतविग्रहाय नमोऽवधूतद्विजबन्धुलिङ्ग निगूढनित्यानुभवाय तुभ्यं ज्वरामयार्तस्य यथा गदं सत् निदाघदग्धस्य यथा हिमाम्भः कुदेहमाना हि विदष्टदृष्टेः ब्रह्मन्वचस्ते मृतमौषधं मे तत्साद्भवन्तं मम संशयार्थं प्रक्ष्यामि पश्चादधुना सुबोधम् अध्यात्मयोगे ग्रथितं तवोक्तम् आख्याहि कौतूहलचेतसो मे यदाह योगेश्वरदृश्यमानं क्रियाफलं सद्व्यवहारमूलं न ह्यञ्जसा तत्त्वविमर्शनाय भवानुमुस्मिन् भ्रमतो मनो मे। ब्राह्मण उवाच अयं जनो नाम चलन् पृथिव्यां यः पार्थिवः पार्थिवकस्य हेतोः तस्यापि चाङ्घ्योरधिगुल्फजङ्घा जानोरुमध्योर्शिरोधरांसा अंसेऽधिदार्वी शिविका च यस्यां सौवीरराजेत्यपदेश आस्ते यस्मिन् भवान् रूढनिजाभिमानो राजास्मि सिन्धुष्विति दुर्मदान्धः शोच्यान्निमास्त्वम् अधिकष्टदीनान् विष्टयान्निगृह्णन् निरनुग्रहोऽसि जनस्य गोप्तास्मि विकथ्यमानो न शोभसे वृद्धसवासु दृष्टः यदाचितावेव चराचरस्य विदां निष्ठां प्रभवं च नित्यं तन्नामतोऽन्यद्व्यवहारमूलं निरूप्यतां सत्क्रिययानुमेवम् एवं निरुक्तं क्षितिशब्दवृत्तं सन्निधानात् परमाणवो ये अविद्यया मनसा कल्पितास्ते येषां समूहेन कृतो विशेषः एवं कृशं स्थूलमणुर्बृहद्यद् सच्च सज्जीवं जीवमन्यत् द्रव्यस्वभावाशयकालकर्म नाम्ना जयावेहि कृतं द्वितीयं ज्ञानं विशुद्धं परमार्थमेकम् अनन्तरं तत् बहिर्ब्रह्म सत्यं प्रत्यक्प्रशान्तं भगवच्छब्दसंज्ञं यद्वासुदेवं कवयो वदन्ति रहुगणैस्तत्तपसा न याति न चेज्जया
निर्वपणाद्ग्रहाद्वा न छन्दसा नैव जलाग्निसूर्यैर्विना महत्पादरजोऽभिषेकम् यत्रोत्तमश्लोकगुणानुवादः प्रस्तूयते ग्राम्यकथाविघातः निषेव्यमाणोऽनुदिनं मुमुक्षोर्मतिं सतीं यच्छति वासुदेवे। अहं पुरा भरतो नाम राजा विमुक्तदृष्टृतसङ्गबन्धः आराधनं भगवत इह मानो मृगो भवं मृगसंगार्धतार्थ सा मां स्मृतिर्मृगदेहेऽपि वीर कृष्णार्चन प्रभवानो जहाति अथो अहं जनसंगादसंगो विसङ्कमानो विव्रतश्चरामि तस्मान्नरो सुसङ्गजात ज्ञानासीनेहैव विवृक्णमोह हरिं तदिहा कथन श्रुताभ्यां लब्धस्मृतिर्यातयति पारमध्वनः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां ब्राह्मणरघुगणसंवादे 12वां बोलो वृंदावन बिहारी लाल की जय। अथ त्रयोदशोऽध्यायः। ब्राह्मण उवाच दुरत्यये ध्वन्यजया निवेशितो रजस्तमः सत्त्वो विभक्तकर्मदृक् स एष सार्थोऽर्थपरः परिभ्रमन् भवाड्डवीं याति न शर्म विन्दति यस्यामिमे षण्णरदेवदस्यवः सार्थं विलुम्पन्ति कुनायकं बलात् गोमायवो यत्र हरन्ति सार्थिकं प्रमत्तमावेश्य यथोरणं वृकाः प्रभूतवीरोत्तरणगुल्मगह्वरे कठोरदंशैर्मशकैरुपद्रुतः क्वचित्तु गन्धर्वपुरं प्रपश्यति क्वचिच्चासुरयोर्मुखगृहम् निवासतो ये द्रविडात्मबुद्धिस्ततस्ततो धावति भो अटव्यां क्वचिच्च वात्योत्थितपांशुधूम्रा दिशो न जानाति रजस्वलाक्षः अदृश्यझिल्लीष्वन्कर्णशूल उलूकबाह्वीर्य अथितान्तरात्मा अपुण्यवृक्षाश्रयते क्षुधार्तितो मरीचितो यान्यभिधावति क्वचिद्द्वितो या सरितोऽभियाति परस्परं चालसते निरन्धः आसाद्य दावं क्वचिदग्नितप्तो निर्वेद्यते क्वच यक्षैर्हृताशुः शूरैर्हृतस्वः क्वच निर्विण्णचेताः शोचन् विमुह्यन् उपयाति कश्मलं क्वचिच्च गन्धर्वपुरं प्रविष्टः प्रमोदिते निर्वृतवन्मुहूर्तं चलन् क्वचित् कण्टकसर्कराङ्घ्रिर्नगारुरुक्षुर्विमना इवास्ते पदे पदे व्यन्तर्वहनिनार्दितः कौटुम्बिकः क्रुध्यति वै जनाय क्वचिन्निगीढो अजग्राहिना जनो नावैति किञ्चिद् विपिने अपविद्धः दष्टः स्मृशेते क्वचदन्धशूकैरन्धोन्धकूपे पतितस्तमिश्रे कर्हिष्मचिच्छुद्ररसान् विचिन्वन् स्तन्मक्षिकाभिर्व्यथितो विमानः तत्रातिकृच्छ्रात् प्रतिलब्धमानो बलाद् विलुम्पन्त्यथ तं ततोऽन्ये क्वचिच्च शीतातपावातवर्ष प्रतिक्रियां कर्तुमनीश आस्ते क्वचिन्मिथो विपणन्यच्च किञ्चिद् विद्वेषमृच्छत्युत वित्तसाठ्यात् क्वचित्
क्वचित् क्षीणधनस्तु तस्मिन् शय्यासनस्थानविहारहीनः याचन्पराधप्रतिलब्धकामः पारख्यदृष्टिर्लभतेव मानम् अन्योन्यवित्तव्यतिसङ्गवृद्ध वैरानुबन्धो विवहन्मिथश्च अध्वन्यमुष्मिन्नुरुकृच्छ्रवित्त बाधोपसर्गैर्विहरन् विपन्नः तास्तान् विपन्नाश हि तत्र तत्र विहाय जातं परिगृह्य सार्थः आवर्ततेऽद्यापि न कश्चिदत्र वीराध्वनः पारमुपैति योगम् मनस्विनो निर्जितदिग्गजेन्द्रा ममेति सर्वे भुवि बद्धवैराः मृधे शरीरन्न तु तद्भजन्ति यन्यस्तदण्डो गतवैरोभियाति प्रसज्जति क्वापि लताभुजाश्रयस्तदाश्रयाव्यक्तपदद्विजस्पृहः क्वचित् कदाचिद्धरिचक्रतस्त्र संसख्यं विधत्ते बककङ्कगृध्रैः तैर्वञ्चितो हंसकुलं समाविशन् न रोचयन् शीलमुपैति वानरान् तज्जातिराशेन सुनिर्वृतेन्द्रियाः परस्परोद्वीक्षणविस्मृतावधिः द्रुमे सुरस्यन्सुतदारवत्सलो व्यवायदीनो विवशः स्वबन्धने क्वचित् प्रमादाद्गिरिकन्देरे पतन् वल्लीं गृहीत्वा गजभीत आस्थितः अतः कथञ्चित् स विमुक्त आपदः पुनश्च सार्थं प्रविशत्यरिन्दम् अध्वन्यमुष्मिन् जयानिवेशितो भ्रमञ्जनोऽद्यापि न वेद कश्चन रहुगणत्वमपि ह्यध्वनोऽस्य सन्न्यस्तदण्डः कृतभूतमैत्रः असज्जितात्मा हरिसेवयाश्रितं ज्ञानाशिमादाय तरातिपारं राजोवाच अहो नृजन्माखिलजन्मशोभनं किं जन्मभिस्त्वपरैरप्यमुष्मिन् न यदृषिकेशयशः कृतात्मनां महात्मनां वः प्रचुरः समागमः न यद्भुतं त्वच्चरणाब्जरेणुरभिर्हताहसो भक्तिरधोक्षजे मला मुहूर्तिकाद्यस्य समागमाच्च मे दुस्तर्कमूलोपहतो विवेकः नमो महद्भ्योऽस्तु नमः शिशुभ्यो नमो युवभ्यो नम आवटुभ्यः ये ब्राह्मणागामवधूतलिङ्गाश्च चरन्ति तेभ्यः शिवमस्तु राज्ञम्। श्री शुक उवाच इत्येवम् उत्तरामातः स वै ब्रह्मर्षि श्रुतः सिन्धुपतये आत्मशतत्वं विगणयतः परानुभावः परं कारुणिकतयो उपदिश्य रहुगणेन सकरुणम् अभिवन्दित चरण आपूर्णार्णव इव निभृतकर्णोर्म्याशयो धरणिमिमां विचचार सौवीरपतिरपि सुजनसमवत् गत परमात्मसत्तत्व आत्मन्यविद्यारूपितां च देहात्ममतिं विससर्ज एवं हि नृप भगवदाश्रितानुभावः सौवीरपतिरपि सुजनसमवत् गत परमात्मसत्त्व आत्मन्यविद्यारूपितां च देहात्मतिं विससर्ज एवं हि नृप भगवदाश्रितानुभावः। राजोवाच यो ह वा इह बहुविधा महाभागवत
त्वया विहितः परोक्षेण वचसा जीवलोकभवाध्वासा हार्यमनीषया कल्पितविषयो नाञ्जसा व्युत्पन्नलोकसमधिगमः अथ तदेवैतद्दुर्गमं सामवेतानुकल्पेन निर्दिश्यतामिति। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमे स्कन्धे त्रयोदशोऽध्यायः। बोलो वृंदावन बिहारी लाल की जय। त्वदीयं वस्तु गोविन्दं तुभ्यमेव समर्पयेत्।